मृत्युञ्जय कवच। भैरव उवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयाख्यस्य न देयं परमाद्भुतं यं धृत्वा च पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरि तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने विनियोगः। अस्य श्रीमहामृत्युञ्जयकवचस्य भैरव ऋषिः गायत्री छन्दः मृत्युञ्जय रुद्रो महादेवो देवता ॐ बीजं जूं शक्तिः सः कीलकं होमिति तत्त्वं च चतुर्वर्गसाधने विनियोगः। चन्द्रमण्डलमध्यस्थे रुद्रभाले विचिन्त्यते तत्रस्थं चिन्तयेत् साध्यं मृत्युमाप्नोति जीवित ॐ जूं सः ह्रौं शिरं पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं च ॐ ह्रौं भ्रुवो सदाशिवः नीलकण्ठोऽवतान्नेत्रे कपर्दीमेवतच्छुति त्रिलोचनोऽवताद्गण्डौ नासामे त्रिपुरान्तकः मुखं पीयूषघटमृद ओष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षी कुबेरवरदः पार्श्वौ मे मार्शासनः सर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायात् उरुमेन्धकघातनः जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः गुल्फोपाया जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्त मघोरः पातु मां सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातु मृतेश्वरः पूर्वे बलविकर्णो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः ईशान्यामीश्वरः पायात् आग्नेयामग्निलोचनः नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथन पाताले परमेश्वरः दक्षदिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये पायादों जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रां सुखं लक्ष्मीं आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो
देवी सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिव इति रुद्रयामले तन्त्रे देवीरहस्ये मृत्युञ्जय पञ्चाङ्गे मृत्युञ्जय कवचम्।